श्रीवत्सगोत्र संजातं पद्माकरगुरुं भजे। श्रीरामरक्षास्तोत्रम्। न शक्यसे वारयितुं गच्छेदानीं रघुत्तमा शीघ्रं च विनिवर्तस्व वर्तस्व च सतां क्रमे यं पालयसि धर्मं त्वं धृत्या च नियमेन च स वै राघव शार्दूला धर्मस्त्वामभिरक्षतो येभ्यः प्रणमसे पुत्र चेत्येष्वायतनेषु च ते च त्वामभिरक्षन्तो वने सह महर्षिभिः यानि दत्तानि तेस्त्राणि विश्वामित्रेण धीमता तानि त्वामभिरक्षन्तु गुणैः समुदितं सदा पितृशुश्रूषया पुत्रा मातृशुश्रूषया तथा सत्येन च महाबाहो चिरञ्जीवाभिरक्षितः समित्कुशपवित्राणि वेद्यश्चायतनानि च स्तण्डिलानि च चित्राणि शैलाः वृक्षाः क्षुपाः ह्रदाः पतङ्गाः पन्नगाः सिंहाः त्वां रक्षन्तु नरोत्तमा स्वस्ति साध्याश्च विश्वे च मरुतश्च महर्षयः स्वस्ति धाता विधाता च स्वस्ति पूषा भगोर्यमा लोकपालाश्च ते सर्वे वासवप्रमुखास्तथा ऋतवश्चैव पक्षाश्च मासा संवत्सराः शपाः दिनानि च मुहूर्ताश्च स्वस्ति कुर्वन्तु ते सदा स्मृतिर्धृतिश्च धर्मश्च पान्तु त्वां पुत्र सर्वतः स्कन्दश्च भगवान् देवः सोमश्च स बृहस्पतिः सप्तर्षयो नारदश्च ते त्वां रक्षन्तु सर्वतः याश्चापि सर्वतः सिद्धाः दिशश्च सदिगीश्वराः स्तुता माया वने तस्मिन् पान्तु त्वां पुत्रनित्यशः शैलाः सर्वे समुद्राश्च राजा वरुण एव च द्यौरन्तरिक्षं पृथिवी नद्यः सर्वाः तथैव च नक्षत्राणि च सर्वाणि ग्रहाश्च सह देवताः अहोरात्रे तथा सन्ध्ये पान्तु त्वां वनमाश्रितम् ऋतवश्चैव षट्पुण्या मासाः संवत्सरास्तथा कलाश्च काष्ठाश्च तथा तव शर्म दिशन्तु ते महावने विचरतो मुनिवेशस्य धीमतः तवादित्याश्च दैत्याश्च भवन्तु सुखदाः सदा राक्षसानां पिशाचानां रौद्राणां क्रूरकर्मणां क्रव्यादानां च सर्वेषां मा पुत्रकते भयम् लवगाः वृश्चिकाः दंशाः मशकाश्चैव कानने सरीसृपाश्च कीटाश्च मा भुवन् गहने तव महाद्वीपाश्च सिंहाश्च व्याघ्राः रुक्षाश्च दंष्ट्रिणः महिषाः शृङ्गितौ रौद्राः न ते द्रुह्यन्तु पुत्रका द्रुमांस भोजना रौद्र ये चान्ये सत्त्वजातयः मा च त्वां हिंसिषुः पुत्र मया सम्पूजितास्त्विह आगमास्ते शिवाः सन्तु सिद्ध्यन्तु च पराक्रमाः सर्वसम्पत्तये राम स्वस्ति मान् गच्छ पुत्रका स्वस्ति ते स्वन्तरिक्षेभ्यः पार्थिवेभ्यः पुनः पुनः सर्वेभ्यश्चैव देवेभ्यो ये च ते परिपन्थिनः गुरुः सोमश्च सूर्यश्च धनदोधयमस्तथा पान्तु त्वामर्चिता रामा दण्डकारण्यवासिनम् अग्निर्वायुस्तथा धूमो मन्त्राश्चर्षिमुखाच्युताः उपस्पर्शनकाले तु पान्तु त्वां रघुनन्दना सर्वलोकप्रभुर्ब्रह्मा भूतभर्ता तथर्षयः ये च शेषाः सुरास्ते त्वां रक्षन्तु वनवासिनम् इति माल्यैः सुरगणान् गन्धैश्चापि यशस्विनी स्तुतिभिश्चानुरूपाभिः आनर्चायतलोचना ज्वलनं समुपादाय ब्राह्मणेन महात्मना आमयामास विधिना राममङ्गलकारणात् घृतं श्वेतानि माल्यानि समिदः श्वेतसर्षपान् उपसम्पादयामास कौसल्या परमाङ्गना उपाध्यायः सविधिना उक्त्वा शान्तिमनायम् पुराहव्यावशेषेण बाह्यं बलिमकल्पयत् मधुदध्यक्षतघृतैः स्वस्ति वाच्यद्विजांस्ततः वाचयामास रामस्य वने स्वस्त्यजनक्रियाः
ततस्तस्मै द्विजेन्द्राय राममाता यशस्विनी दक्षिणां प्रददौ काम्यां राघवं चेदमब्रवीत् यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनासे समभवत् तत्ते भवतु मङ्गलम् यन्मङ्गलं सुवर्णस्य विनता कल्पयत् पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम् अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य यत् अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम् स्त्रीन् विक्रमान् प्रक्रमतो विष्णोरमिततेजसः यदासीन्मङ्गलं राम तत्ते भवतु मङ्गलम् ऋतवः सागराद्वीपा वेदालोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे पञ्चविंशः सर्गः। सर्वं श्रीगुरुचरणारविन्दार्पणमस्तु। फलं गुरोः प्रवर्धताम्।